हरिः ओं स्वस्ति नः इन्द्रो वृद्धासुराः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नक्षारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातुः ॐ बृहस्पतिः मरुतः प्रसन्नादरे शुभं व्यावानः विदधेषु जगन्मया यज्ञे देवः मनवः सुरचार्षसो विश्वेनो देवा अवसहामनि भद्रं कर्णेभिः शृणुर्यम्यः शतमिनो वन्दि देवा यद्रा नजरसा तनो वनाम्मा ओदासो शतपितरो भवन्ति मानो मझारख जगतः वदिदेधौ रजदेः माता सपितः सपुत्रः विश्वेनो देवाः रजदेः पञ्चजनः यजदेः धम्मः अन्धौ सन्धिरन्तरिक्षगं सन्धिः पृथिवीः सन्धिः रापः सन्धिः रोगधयः सन्धिः वनस्पतयः सन्धिः विश्वदेवः सन्धिः ब्रह्मसन्धिः सर्वगं सन्धिः सामः सन्धिरेधिर्वे यतो यतः समेहजे ततो नो भयङ्करो सारः पशुभ्यः सुसन्धिर्भवतु ॐ श्रीमन्महागणाधिपते नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वर्याभ्यां नमः सतीवृन्द्रयाभ्यां नमः मातापिता चरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो जवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सिद्धिबुद्धि सहिताय श्रीमन्महागणाधिपते नमः ॐ साक्षेवदन्तक्ष कपिलो गजगणनक लम्बोदरा सविगतो विघ्ननाशो विनायक धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजानन द्वासतानीव नामानि यः प्रदयादवे विद्यारम्भे विवाहे च पर्वसे निर्गमे संग्रामे संकटे चैव विघ्नकस्य न जायते सूत्रामरं देवं ससेवर्णं चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीसिद्धार्थसिद्धार्थे पूजितोऽयं सुरासर्वे सर्वविघ्नो हर तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते सर्वदा सर्वकारेषु नास्ति तेषां मङ्गलात् येषां हृदयस्थो भगवान् मङ्गल्यं तनोहरि तदेव लगनां सुदिनां तदेव ताराबलञ्चं धवलां तदेव विद्याबलं दे प्रबलं तदेव लक्ष्मीपदे हृदयः स्मरामि लक्ष्मीपदे हृदयः स्मरामि लाभः तेषां जहतेषां कृतेषां राज्यः येषामधिभरस्याम हृदयस्तनो जनार्दन ॐ जद्धोगेषु होगेषु शक्तिपार्थो धनुधर तदसेवभ्यो महादेवञ्जरं महा